परमजी शक्त्या सम्पूर्णवर्ष 2025 सफलं भवतु इति वार्षिकपरं निवेदनम् अस्ति। पप्रवा 1तः 8 पर्यन्तं परमं शरणं गच्छामि, हंसं शरणं गच्छामि, अद्वैतं शरणं गच्छामि, आनंदं शरणं गच्छामि, चरणं शरणं गच्छामि। हे परम जी, मुझ पर कृपा करो। सिर झुकाकर परम जी को नमस्कार करते हूँ। पप्रवा 9 परम जी अस्मिन् परम निवेदने स्वस्य दिव्यशक्तिं देहि। वर्ष 2025 मम कृते P3Y कृते च लाभप्रदं कुरुत्। परमजी भवतः शक्तिनां 2024 वर्षस्य सम्पूर्णवर्षं सम्यक् अभवत्। थैंक योर होलिनेस परमजी। धन्यवाद। अस्मिन् वर्षे मम व्यवसाये, कृषिक्षेत्रे, पशुपालने, नौकरीकार्ये अधिकां सफलतां ददातु। अहं स्वदेशं समृद्धं कर्तुम् इच्छामि। अधिकं धनम् आगच्छति, न्यूनः व्ययः तत् कुरु। धनस्य समुचितरूपेण उपयोगः करणीयः। अहं P3Y प्रचारार्थमपि व्यययिष्यामि। ऋणमुक्तिं ददातु। धनेन प्रगति तथा व्यापारे प्रगति कृत्वा अपि अहं परमजी सम्मुखे डॉक्टर अजित सम्मुखे विनम्रः एव तिष्ठामि। P3Y कृते समयं गृह्णामि। चार्टर्ड अकाउण्टेण्ट् इत्यादयः मम पक्षे एव तिष्ठन्ति। गुरुवासरे आयवृद्धि P3Y कक्षायां भागं गृह्णात्। अहं जनान् वक्ष्यामि। आयवृद्धिवर्गे चिकित्साशक्तिसत्रं भविष्यति। यत् कस्यापि रोगात् राहतं दास्यति। मम शारीरिकविकासः शीघ्रं भवतु। मम लक्ष्याणि सिद्धानि भवन्तु। मम लम्बितं कार्यं शीघ्रं सम्पन्नं कुर्वन्तु। अस्मिन् वर्षे अहं यत् प्रकरोमि तत् अन्येषाम् अपि कुर्वन्तु। ते सर्वे कामाः सिद्धयन्तु। यशः ददातु। अहम् अतीव उत्तमः P3Y प्रचारकः भवितुम् इच्छामि। तथा च परमजीस्य प्राणिनः अन्वेष्टुम् इच्छामि। मिशन P3Y कैलेंडर। अहं सप्ताहे 1तः 10 घण्टापर्यन्तं मम क्षेत्रे प्रत्येक गृहे P3Y कैलेंडर तथा गुडलक पत्रकार्ड प्रदास्यामि। अहं प्रति बुधवासरे, मासस्य अन्तिमबुधवासरे च मम प्रचारकार्यस्य सूचनां डॉक्टर अजिताय करिष्यामि। अहं कृषकान् वक्ष्यामि। P3Y शक्त्या अधिकं सस्यं भविष्यति। पशूनां दुग्धस्य वृद्धिः भविष्यति। गुणवत्ता वर्धते। महत् लाभः भविष्यति। साहसं ददातु। अपरिचितेभ्यः P3Y इत्यस्य प्रचारार्थ साहसं ददातु। P3Y इत्यस्य रक्षणं कुर्वन्तु। चोरान् दुष्टान् च वर्गात् दूरं स्थापयन्तु। अहं प्रामाणिकः, आज्ञाकारी, वीरः P3Y कर्ता अस्मि। अन्येषाम् अपि करिष्यामि। जनवरी मासे अस्मिन् शरदृतौ शरीरं मनः च स्वस्थं भवति। रोगप्रतिरोधकशक्तिः च वर्धते। शीत, मलेरिया, डेंगू आदि न पीडित करे। यदि व्याधि भवति तर्हि पप्रजलात् दूरं तिष्ठन्तु। मासस्य अन्तिमे रविवासरे रोगनिवारण P3Y कक्षायां भागं गृह्णात्। मनः च मम कृते P3Y कृते सुखी कुरु। अहं नित्यं परमयोगं करिष्यामि। प्रतिदिनं 3 वारं परमयोगं, 3 वारं वा अधिकवारं विशेष परमयोगं च करिष्यामि। सद्बुद्धिः वर्धयन्तु। सम्यक् शीघ्रं च निर्णयं कुर्वन्तु। अग्रे गच्छामि। मनसि दोषान् अपसारयतु। परम ध्याने दिव्यः अनुभवः भवतु। ऊर्जावान् उत्साही च तिष्ठतु।
न्यूनसमये अधिकं कार्यं कुर्वन्तु। मया जनहिताय पृथिव्याः सार्वजनिककार्यमपि कर्तव्यम्। शुक्रवासरे अहं पृथिव्याः इंटरनेशनल क्लब मीटिंग, परमजी वचन वाञ्छन् तथा परमजी ध्यान कक्षा इत्यत्र भागं गृह्णामि। अहं जनान् वक्ष्यामि। शुक्रवासरे कक्षायां पाठिता इच्छापूर्तिविधिः, दुःखनिवृत्तिविधिः च लाभप्रदः अस्ति। वर्ष 2025 पृथिव्याः इत्यस्य तार्किकप्रचारार्थ विशेषबुद्धिं शक्तिं प्रदत्वं। दैनिकं साप्ताहिकं च ऑनलाइन पृथिव्याः कक्षासु भागं गृह्णात्। पृथिव्याः THF अथवा अन्येषु शाखाचैनलेषु अहं देशे विश्वे च विपत्तिग्रस्तानां जनानां कृते गुड्लक् पत्रकार्ड् प्रदास्यामि। परमयोगं च पाठयिष्यामि। अहं जनान् पृथिव्याः इत्यस्य 3 महान् सिद्धान्तान् वदन् एव भविष्यामि। प्रथमं, सत्यं पृथिव्याः शक्तिः कार्यं सम्पादयति। विश्वे एतादृशी विधिः नास्ति यस्मिन् पृथिव्याः शक्तिः न चालिता। द्वितीय, पात्रता, प्रामाणिकता, आज्ञापालन, वीरता। हसन भव, मां हसन भव। पृथिव्याः कक्षासु उपस्थिताः भवन्तु। उमरगामं गच्छन्तु। तृतीय, जयघोष। उपदेशं विना मोक्षः नास्ति। मम कुटुम्बे शान्तिः सुखं च भवतु। मया अनावश्यकं क्रुद्धं न कर्तव्यम्। बालकाः अग्रे गच्छन्ति, उत्तमाः भवन्ति। तेषां सम्यक् मार्गदर्शनं प्राप्नुवन्तु। उत्तमं सङ्गतिप्रदात्वम्। अध्ययनेषु स्मृतिशक्तिं वर्धयन्तु। अहं बोर्ड तथा स्पर्धात्मकपरीक्षायाः छात्रान् वदामि, पृथिव्याः शक्तिः भवन्तम् अधिकं सफलतां दास्यति। परीक्षायां भवन्तः उत्तमाः अङ्काः प्राप्नुयुः। मम बुद्धिं ददातु। बालकेभ्यः पृथिव्याः इत्यस्य 16 संस्काराः ददातु। सत्यं शिक्षयन्तु। प्रार्थनागच्छ परिवारद्वारा पुत्रस्य पृथिव्याः षष्ठीविधि एवं नामकरण संस्कार तथा बंगाले परिवारद्वारा पृथिव्याः मुण्डन संस्कार सम्पन्नं भविष्यति। अहं प्रतिदिनं कुशलं छात्रं परं निवेदनं पाठयिष्यामि। परमविद्या मन्त्रदीक्षां च प्रदास्यामि। गृहे धनवृद्धिहेतु परमलक्ष्मीमन्त्रस्य अपि करिष्यामि। पृथिव्याः गर्भगीताः इति पठिष्यामि। अहं जनान् कथयिष्यामि परममन्त्रदीक्षाविधि। परममन्त्रग्रहणेन मासस्य प्रथम शनिवासरे प्रातः 9 वादने गूगल मीट इत्यत्र कामना शीघ्रं पूर्णा भवति। पितृभ्यः शान्तिं ददातु। पितृदोष, वास्तुदोष, सर्वदोषहरे। पनोति ग्रहाणां दुष्प्रभावः, शत्रुस्य दुष्टदृष्टिः, हानिकारकसङ्गतिः, भूताः, आर्थिकसमस्याः, दुर्घटना, अग्निः, भूकम्पः, तूफानः, प्राकृतिक आपदाः, अतिशयशीतः, नकारात्मकविचाराः इत्यादयः बाधाभ्यः मम परिवारस्य च रक्षणं कुर्वन्तु। गम्भीरस्थितिः न उत्पद्यते। यदि आगच्छति तर्हि अहं पृथिव्याः शक्तिना सह पारं करिष्यामि। अधिकं पृथिव्याः शक्ति इच्छुक कट्टर पृथिव्याः कर्ता परमजी इत्यस्य आदेशानुसारम् उमरगाम PDME यात्रां निरन्तरं करिष्यति। उमरगाम PDME यात्राकक्षायां भागं गृहीत्वा पितृदोषात् मुक्तिं प्राप्तुं सहायकं भवति। उमरगामे परमजीनां PDME शक्ति कुम्भशक्ति स्थापितः अस्ति। कस्यापि तीर्थयात्रायाः अनन्तरं वा
प्रयागराजस्य कुम्भस्नानान्तरं वा उमरगाम पीडीएमई नगरं गमनेन यात्रा अधिका फलदायी भविष्यति। उमरगाम पीडीएमई यात्रा पितृशांति कक्षा एवं रोग निवारण P3Y कक्षा 2025 जनवरी 26 रविवासरः प्रातः 9:30 वादने। कक्षायाः अनन्तरं चिकित्साशक्तिविधिः भविष्यति। सर्वेभ्यः रोगिभ्यः सूचयन्तु, यः आगच्छति सः प्राप्स्यति। उमरगाम पीडीएमई केन्द्रे आगमनार्थ अहम् ऑनलाइन RSVP करिष्यामि। तथा च मोबाइल नंबर +91 88 499 69887 इत्यत्र अपि सूचयिष्यामि। अहं P3Y पञ्चाङ्गे लिखितान् सर्वान् उत्सववर्गात् प्रेमेण आचरिष्यामि। P3Y शाखा केंद्र स्थापना दिवस अल्थाण रोड एवं कतारगाम एवं विद्यार्थी P3Y कक्षा जनवरी 5, बाइक रैली जनवरी 11, परमजी जुलूस जनवरी 12, मासिक शिवरात्रि जनवरी 27, अमावस्या बाधा निवारण कक्षा जनवरी 29, मकर संक्रांति P3Y महोत्सव जनवरी 14 मंगलवासरः अपराह्ये 1 वादने जहांगीरपुरा SMC कम्युनिटी हॉल उपस्थिताः। अहम् अपि यथाशक्ति अस्य वर्गस्य आयोजकः भविष्यामि। 2025 वर्षस्य प्रारब्धः परमजी भवद्भ्यः अर्पणम्। मम भाग्यं भद्रं कुरु। अस्य कारणात् अहम् एतत् वार्षिकं परं निवेदनं 2 वा अधिकेभ्यः जनाभ्यः प्रसारयिष्यामि। अस्मिन् वर्षे अहम् उत्तमं कार्यं करिष्यामि। P3Y कार्यकर्तॄणां सेवां करिष्यामि। तेषां प्रति च उत्तमं व्यवहारं करिष्यामि। P3Y केन्द्रं स्वच्छं करिष्यामि। परमजी आज्ञाम् अनुसरिष्यामि। वर्तमान समये अपेक्षया मां सुखी, समृद्धं, शान्तं, स्वस्थं, आनन्दितं, शक्तिशालीं, वीरं, विनयशीलं च कुरु। P3Y इत्यस्य शक्तीनां मम सम्पूर्णवर्ष 2025 जनवरी मासस्य आयं च उत्तमः भवतु। आवश्यकता अनुसार रोगे संकटे मार्गदर्शन हेतु डॉक्टर अजितः मोबाइल नंबर +91 9898 772036 संपर्कं करिष्यामि। अहं डॉक्टर अजितस्य आज्ञानुसारं भविष्यति। प्रवादशः इच्छापूरितमात्रं परमजी प्रति धनं यस्मिन् मुद्रायां भवन्तः अर्जयन्ति राशिः भवन्तः निर्णयं कुर्वन्तु। दास्यामि अथवा परमजी 1 लीटर जलं वा 1 पुष्पं वा अर्पयिष्यामि। पप्रवा 11 इच्छा पूर्णा भवति तदा अहं पकर्मध्ये 1 नूतन व्यक्तिं गुड्लक पप्रकार्ड प्रदास्यामि। 1 ऑनलाइन P3Y कक्षायां भागं गृह्यात्। P3Y वेबसाइट p3ythf.com आगमिष्यति। मम चमत्कारिक P3Y अनुभवं WhatsApp द्वारा 1-2 मिनिट् यावत् प्रेषयिष्यति। मम गृहे P3Y परमज्ञान पत्रिका द्वितीयवर्षस्य 5 अंक P3Y शक्ति से अच्छा कैरियर हिंदी गुजराती प्राप्स्यामि। अहम् अस्य पत्रिकायां वार्षिक सदस्यतां
गृह्यामि। एतत् वार्षिकं परं निवेदनं तस्य फलं परं जी भवद्भ्यः अर्पणम्।